तद्विदुः विदुर्विदुः विदुस्तत् तत्तत् तद्विदुः तद्विदुर्विदुस्तत्तद्विदुस्ते ते विदुस्तत्तद्विदुस्ते विदुस्ते ते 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 विदुः विदुर्विदुः विदुस्ते विदुस्ते ते विदुर्विदुस्ते अमृतत्वममृतत्वं ते विदुर्विदुस्ते अमृतत्वं ते अमृतत्वम् अमृतत्वममृतत्वम् अमृतत्वं ते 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 अमृतत्वं ते अमृतत्वममृतत्वं ते ते अमृतत्वमा नशुरा नशुरमृतत्वं ते ते अमृतत्वमा नशुः अमृतत्वमा नशुः आनशुरा नशुः आनशुरमृतत्वम् अमृतत्वममृतत्वम् अमृतत्वमा नशुः अमृतत्वमा नशुरा नशुरमृतत्वममृतत्वमा नशुः अमृतत्वमित्यामृतत्वम् आनशुरित्या आनशुः राजा वृत्रं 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 राजा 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 वृत्रं राजा वृत्रं वृत्रं राजा राजा वृत्रं जङ्घनत् जङ्घनत् वृत्रं राजा राजा वृत्रं जङ्घनत् वृत्रं जङ्घनत् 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 वृत्रं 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 जङ्घनत् वृत्रं जङ्घनत् जङ्घनत् वृत्रं वृत्रं जङ्घनत् प्राग् वृत्रं जङ्घनत् जङ्घनत् वृत्रं वृत्रं जङ्घनत् प्राग् प्राग् जङ्घनत् वृत्रं वृत्रं जङ्घनत् प्राग् जङ्घनत् प्राग् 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 जङ्घनत् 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 प्राग् जङ्घनत् प्राग् प्राग् जङ्घनत् जङ्घनत् प्रागपाग् जङ्घनत् प्राग् प्राग् जङ्घनत् जङ्घनत् प्रागपागपाग् प्राग् जङ्घनत् जङ्घनत् प्रागपाग् प्रागपाग् अपागपाग् अपाग् प्राग् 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 प्रागपाग् प्रागपागपाग् प्राग् प्रागपागुदाग् प्रागपागपाग् प्राग् प्रागपागुदगुदगपाग् प्राग् प्रागपागुदाग् अपागुदाग् उदगुदाग् उदगपाग् अपागपाग् अपागुदाग् अपागुदगुदगपागपागुदगछा अपागुदगुदगपागपागुदगछा छोदगपागपागुदगछा उदगछा अछाछा अछोदाग् उदगुदाग् उदगछा उदगछा छोदगुदगछा आयजाते यजाते छोदा गुदगछा आयजाते अच्छा आयजाते यजाते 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 छा अच्छा छा अच्छा आयजाते अच्छा आयजाते यजाते छा छा आयजाते वरे वरे यजाते छा छा आयजाते वरे यजाते वरे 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 यजाते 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 वरे यजाते वरे वरे यजाते यजाते वर आपृथिव्याः यजाते वरे वरे यजाते यजाते वर आपृथिव्याः पृथिव्या आवरे यजाते यजाते वर आपृथिव्याः वर आपृथिव्याः पृथिव्याः पृथिव्याः पृथिव्या आवरे वरे वरे वर आपृथिव्याः वर आपृथिव्याः पृथिव्या आवरे वर आपृथिव्याः आपृथिव्याः पृथिव्या इति पृथिव्याः न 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 नान्वनु न न न न नानु नानु अन्वनु अनु न न न नानु नान्वनु न नानु गानि गान्यनु न नानु गानि अनु गानि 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 गान्यनु अन्वनु अनु गानि अनु गानि गान्यन्वनु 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 गान्यनु गान्यनु अन्वनु अनु गानि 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 गान्यनु गान्यन्वनु गानि गान्यनु नुन्वनु गानि गान्यनु नु अनु नु वनु अन्वनु अनु नुन्वन्वनु नु गामानि गमानिन्वन्वनु नु गामानि गमानि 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 नु गामानि गमानि नु गामानि गमानि